कृष्णकवच ब्रह्मोवाच राधाकान्तमहाभाग कवचं यत्प्रकाशितं ब्रह्माण्डपावनं कृपया कथय प्रभो। मां महेशं च धर्मं च भक्तं च भक्तवत्सल तत्प्रसादेन पुत्रेभ्यो दास्यामि भक्तिसंयुताम्। श्रीकृष्ण उवाच शृणु वक्ष्यामि ब्रह्मेश धर्मेन्द्रकवचं परम् अहं दास्यामि युष्मभ्यं गोपनीयं सुदुर्लभं यस्यैकस्यै न दातव्य प्राणतुल्यं मवैव हि यत्तेजो ममादेहेऽस्ति ते तेजं कवचेऽपि च कुरु सृष्टिमिमं धृत्वा धाता त्रिजगतां भुव संहर्त भवाहे शम्भो मम तुल्यो भवे भव। हे धर्मत्वमिवं धृत्वा भव साक्षी च कर्मणां तपसां फलदाता च यूयं भक्तं मध्वरात् ब्रह्माण्डपावनस्यास्य कवचस्य हरिं स्वयं ऋषिश्चन्दश्च गायत्री देवोऽहं जगदीश्वर। धर्मार्थकाममोक्षेषु विनियोगं प्रकीर्तितं त्रिलक्षवारपठनात् सिद्धिदं कवचं विधे यो भवेत् सिद्धकवचो मम तुल्यो भवेत्युस्त तेजसां सिद्धियोगेन ज्ञानेन विक्रमणे च। ॐ हस्य श्रीब्रह्माण्डपावनकवचस्य श्रीहरिवृषिं गायत्रीं छन्दं श्रीकृष्णो देवता धर्म अर्थ काममोक्षेषु विनियोगं वृष्यादिन्यास श्रीहरिवृषये नमः। शिरसि गायत्री छन्दसे नमः मुखे श्रीकृष्णो देवतायै नमः हृदि धर्म अर्थ काममोक्षेषु विनियोगाय नमः सर्वाङ्गे प्रणवो मे शिरः पातु नमो रासेश्वराय च। बालं पायन्नेत्रं युग्मं नमो राधेश्वराय च कृष्णं पायच्छोत्र युग्मं हे हरे घ्राणमेव च जिह्विकां महिञ्जायातु कृष्णयेति च सर्वथा श्रीकृष्णाय स्वाहेति च कण्ठं पातु षडक्षरम् ह्रीं कृष्णाय नमो वक्तं क्लीं पूर्वश्च भुजद्वयं नमो गोपाङ्गनेशाय स्कन्दवष्टाक्षरोऽवतु दन्तपक्तिर्मोष्ठं युग्मं नमो गोपीश्वराय च। ॐ नमो भगवते रासमण्डलेशाय स्वाहा स्वयं वक्षां स्थलं पातु मन्त्रोऽयं षोडशाक्षरम् ऐं कृष्णाय स्वाहेति च कर्णं युग्मं सदावतु ॐ विष्णवे स्वाहेति च कङ्कालं सर्वतोऽवतु ॐ हरये नमः इति पुष्टं पादं सदावतु ॐ गोवर्धनधारिणे स्वाहा सर्वशरीरकं प्राच्यं मां पातु श्रीकृष्णम् आग्नेयं पातु माधवम् दक्षिणे पातु गोपीशो नैऋत्यो नन्दनन्दनम् वारुण्यां पातु गोविन्दो वायुव्यां राधिकेश्वर उत्तरे पातु रासेशम्
ऐशान्यम् अच्युतः स्वयं सततं सर्वतं पातु परो नारायणः स्वयम् इति ते कथितं ब्रह्मन् कवचं परमाद्भुतं मम जीवनतुल्यं च युष्मभ्यं दत्तमेव च।